मित्राणि, नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयम् अष्टमम् अभ्यासं पठामः। एतस्य अभ्यासस्य प्रथमस्य भागस्य आरम्भः भवति। अस्मिन् अभ्यासे वयं भविष्यत्कालः अथवा दृट्लकारः इति विषयं पठामः। कालानां परिचयस्य क्रमे सर्वादौ वयं वर्तमानकालस्य विषये पठितवन्तः। प्रारब्धः अपरिसमाप्तः च कालः वर्तमानकालः भवति इति तत्र वयं पठितवन्तः। वर्तमानकाले लट्लकारस्य प्रयोगः भवति। यथा रामः गच्छति। अत्र गच्छति इति लट्लकारस्य क्रियापदं भवति। तदनन्तरं वयं भूतकालस्य विषये पठितवन्तः। भूतकालार्थम् अस्माभिः सामान्यतया लङ्लकारस्य विषये पठितम्। यत् कार्यम् अद्यतनात् दिनात् पूर्वं जातं भवति तत्र लङ्लकारः भवति। यथा बालकः अगच्छत्। अधुना वयं भविष्यत्कालं जानीमः। भविष्यत्कालः कः कालः भवति? एतस्य कालस्य का परिभाषा भवति? भविष्यत्कालस्य कृते कस्य लकारस्य प्रयोगः भवति इति एतेषां विषयाणां सन्दर्भे वयम् अधुना जानीमः। सर्वादौ मनसि प्रश्नः अस्ति यत् कः एषः भविष्यत्कालः? पश्यन्तु, यः कालः भूतकालः न भवति न च वर्तमानकालः भवति सः कालः भविष्यत्कालः भवति। भविष्यत्कालः अर्थात् आगामी कालः, अर्थात् आने वाला समय। भविष्यत्कालस्य कृते कस्य लकारस्य प्रयोगः भवति? भविष्यत्कालस्य कृते दृट्लकारस्य प्रयोगः भवति। अथवा या क्रिया आगामिनि काले सम्भाविता तत्र दृट्लकारः भवति। अधुना अहं कानिचन वाक्यानि लिखामि। भवन्तः ध्यानेन पश्यन्तु। मम पिता अद्य आगतः। सः श्वः गमिष्यति। अद्य सोमवासरः। श्वः मङ्गलवासरः भविष्यति। अद्य मम उपवासः। श्वः भोजनं करिष्यामि। श्वः मम विद्यालये उत्सवः। अहं पारितोषिकं लप्स्ये। एतेषु वाक्येषु भवन्तः पश्यन्ति यत् रेखाङ्कितानि क्रियापदानि दृट्लकारे सन्ति। अधुना प्रतिवाक्यं विश्लेषणं कुर्मः। इदं प्रथमं वाक्यम्। मम पिता अद्य आगतः। सः श्वः गमिष्यति। पिता कदा आगतवान्? पिता अद्य आगतवान्। तस्य गमनक्रिया कदा भविष्यति? तस्य गमनक्रिया श्वः भविष्यति। श्वः कः कालः भवति? श्वः यः कालः भवति सः आगामी कालः भवति। मतलब आने वाला समय। अतः तस्मिन् आगामिनि काले या क्रिया भवति तां क्रियां वक्तुं वयं दृट्लकारस्य प्रयोगं कुर्मः। गमिष्यति इति दृट्लकारस्य क्रियापदम् अस्ति। द्वितीये वाक्ये अपि तथैव। अद्य सोमवासरः। श्वः मङ्गलवासरः भविष्यति। अत्रापि यः मङ्गलवासरः अस्ति सः आगामी काले भविष्यति। अतः वयं
मङ्गलवासरस्य कालं वक्तुं भविष्यति इति दृट्लकारस्य प्रयोगं कुर्मः। अत्र मङ्गलवासरः वर्तमानकाले नास्ति, न च भूतकाले आसीत्। मङ्गलवासरः भविष्यत्काले भविष्यति, अर्थात् श्वः भविष्यति। अग्रिमं वाक्यं पश्यन्तु। अद्य मम उपवासः, श्वः भोजनं करिष्यामि। उपवासः अद्य अस्ति, परन्तु भोजनक्रिया तु अद्य नास्ति। भोजनक्रिया कदा भविष्यति? भोजनक्रिया आगामिनि काले भविष्यति, अर्थात् श्वः भविष्यति। अतः करिष्यामि इति लृट्लकारस्य प्रयोगं कुर्मः। अन्तिमं वाक्यम् अस्ति श्वः मम विद्यालये उत्सवः, अहं पारितोषिकं लप्स्ये। उत्सवः श्वः अस्ति, अतः पारितोषिकस्य प्राप्तिः कदा भविष्यति? पारितोषिकस्य प्राप्तिः अपि श्वः एव भविष्यति। अतः लप्स्ये इति दृट्लकारस्य क्रियापदस्य प्रयोगं कुर्मः। लप्स्ये अर्थात् प्राप्तिं करिष्यामि। अधुना एतेषु वाक्येषु यानि क्रियापदानि सन्ति तेषां वर्तमानकाले रूपाणि पश्यामः। रेखाङ्कितानि क्रियापदानि एतानि सन्ति: गमिष्यति, भविष्यति, करिष्यामि, लप्स्ये। गमिष्यति इति भविष्यत्काले भवति अथवा दृट्लकारे भवति। एतस्य वर्तमानकाले अथवा लट्लकारे गच्छति इति क्रियापदं भवति। एवमेव भविष्यति इति क्रियापदस्य वर्तमानकाले भवति इति क्रियापदं भवति। करिष्यामि इत्यस्य करोमि इति भवति। लप्स्ये इत्यस्य च लभे इति भवति। अधुना दृट्लकारस्य क्रियापदानां निर्माणं कथं भवति इति सामान्यतया जानीमः। यदि वयं लट्लकारस्य क्रियापदानि जानीमः तर्हि तु दृट्लकारस्य क्रियापदं निर्मातुं क्लेशः एव न भवति। वयम् अतीव सरलतया लट्लकारस्य दृट्लकारे परिवर्तनं कर्तुं शक्नुमः। दृट्लकारे क्रियापदानां निर्माणार्थं केचन नियमाः सन्ति। के ते नियमाः इति पश्यामः। तत्र प्रथमः, भविष्यत्काले वर्तमानकालवत् एव प्रत्ययाः भवन्ति, अर्थात् येषां नवप्रत्ययानाम् उपयोगं वयं वर्तमानकाले कुर्मः ते एव प्रत्ययाः भविष्यत्काले अपि भवन्ति। उदाहरणार्थं गम् धातोः लट्लकारे गच्छति इति रूपं भवति, दृट्लकारे गमिष्यति इति भवति। वयं पश्यामः यत् गच्छति इत्यत्र गमिष्यति इत्यत्र च समानः ति इत्येव प्रत्ययः अस्ति। प्रथमपुरुषे द्विवचने गमिष्यतः, बहुवचने गमिष्यन्ति इति। मध्यमपुरुषे एकवचने गमिष्यसि, द्विवचने गमिष्यथः, बहुवचने गमिष्यथ इति। उत्तमपुरुषे च एकवचने गमिष्यामि, द्विवचने गमिष्यावः, बहुवचने च गमिष्यामः इति क्रियापदानि भवन्ति। ति प्रत्ययः तु अस्माभिः पठितः एव। ति प्रत्ययं विहाय अन्ये के प्रत्ययाः सन्ति? अन्ये तः, अन्ति, सि, थः, थ, मि, वः, मः इति एते सन्ति। एतान् प्रत्ययान् दृट्लकारस्य क्रियापदेषु
क्रमशः पश्यन्तु, किम् एते तेषां क्रियापदानाम् अन्ते सन्ति वा? आम्, सत्यम्, सर्वत्र क्रमशः सन्ति। यथा गमिष्यतः इत्यत्र अन्ते तः, गमिष्यन्ति इत्यत्र अन्ति, गमिष्यसि इत्यत्र सि, गमिष्यथः इत्यत्र थः, गमिष्यथ इत्यत्र थ, गमिष्यामि इत्यत्र मि, गमिष्यावः इत्यत्र वः, गमिष्यामः इत्यत्र च मः इति एते प्रत्ययाः लट्लकारवत् एव सन्ति। तर्हि एकः विषयः मनसि दृढतया स्थापनीयः यत् लट्लकारस्य प्रत्ययाः दृट्लकारे अपि अवश्यं भवन्ति एव। दृट्लकारस्य क्रियापदस्य निर्माणार्थं द्वितीयः नियमः एषः भवति। दृट्लकारे धातोः प्रत्ययस्य च मध्ये स्य इति योज्यते। क्रियापदस्य निर्माणार्थं धातोः प्रत्ययस्य च आवश्यकता भवति। यथा गच्छति इत्यत्र गम् धातुः भवति। ति इति प्रत्ययस्य योजनेन गच्छति इति क्रियापदं भवति। दृट्लकारे वयं धातोः प्रत्ययस्य च मध्ये स्य इति योजयामः। क्रियापदानां मध्ये वयं यस्य योजनं कुर्मः तत् विकरणम् इति उच्यते। स्य इत्यपि विकरणम् अस्ति। अस्माकं सविधे गम् इति धातुः अस्ति। ति इति च प्रत्ययः अस्ति। मध्ये स्य इति विकरणं योजयामः। गम् स्य ति इति भवति। अत्र दृट्लकारस्य विषये अग्रिमं नियमं पश्यन्तु। दृट्लकारे स्य इति विकरणात् पूर्वम् इ वर्णं योजयामः। गम् स्य ति इत्यत्र विकरणं किमस्ति? विकरणं स्य इति अस्ति। सम्यक्। स्य इति विकरणात् पूर्वम् इ वर्णं योजयामः। गम् इ स्य ति इति भवति। स्य इति विकरणात् पूर्वम् इ वर्णः तत्रैव योजयितुं शक्यते यत्र धातुः सेट् भवति। अर्थात् मध्ये इकारं योजयितुं धातुः अवश्यं सेट् भवेत्। अत्र शङ्का भवति यत् अयं सेट् धातुः कः भवति? ध्यानेन शृण्वन्तु। इट् सहितः अथवा इट् युक्तः धातुः सेट् भवति। अर्थात जिस धातु के साथ इट को जोड़ा जाता है वह धातु सेट् होता है। एवं तर्हि एषः इट् कः भवति? इ वर्णस्य एव अपरं नाम इट् इति भवति। अर्थात् इट् इत्युक्ते इकारः। गम् इति धातुः दृट्लकारे सेट् अस्ति। अर्थात् इकारयुक्तः भवति। अतः स्य इति विकरणात् पूर्वम् इ वर्णं योजयामः। गम् इ स्य ति इति भवति। अत्र पुनः एकः प्रश्नः मनसि उत्पन्नः भवति। किं सर्वे अपि धातवः सेटः भवन्ति वा? न, तथा नास्ति। सर्वे धातवः सेटः न भवन्ति। केचन धातवः अनिटः भवन्ति। अर्थात् केचन धातवः इट् युक्ताः न भवन्ति। एवं वा? तर्हि के धातवः सेटः भवन्ति, के च अनिटः भवन्ति? के धातवः सेटः, के च अनिटः इति तु वयम् अन्यस्य पाठस्य अनुशिक्षणे कदाचित् पठिष्यामः। अस्मिन् पाठे
के धातवः सेट् धातवः सन्ति, के च अनिट् धातवः सन्ति इति सूक्ष्मतया अत्रैव सूचयामः। यथा गम् इति धातुः सेट् भवति, अतः एव अत्र स्य इति विकरणात् पूर्वम् इकारः आगच्छति। ऋट्लकारस्य विषये अग्रिमः नियमः एवं भवति। इकारात् परे यः स् वर्णः भवति तस्य स्थाने ष वर्णः आगच्छति। तर्हि दृष्ट्वा वदन्तु, किं गम् इ स्य ति इत्यत्र इकारात् परे सवर्णः अस्ति वा? स्य इत्यस्य आरम्भे सवर्णः इकारात् परे अस्ति। एतस्य सकारस्य स्थाने ष वर्णम् आनयामः। गम् इ ष्य ति इति भवति। मेलनेन गमिष्यति इति दृट्लकारस्य क्रियापदं भवति। अधुना गम् धातोः अन्यानि अपि रूपाणि पश्यन्तु। गमिष्यतः, गमिष्यन्ति इति प्रथमपुरुषः। मध्यमपुरुषे गमिष्यसि, गमिष्यथः, गमिष्यथ इति क्रियापदानि भवन्ति। एतेषु क्रियापदेषु मात्रं तः, न्ति, सि, थः, थ इति एतेषां प्रत्ययानामैव क्रमशः परिवर्तनं कर्तव्यं भवति। अन्यत् सर्वं कार्यं तु गमिष्यति इति रूपवत् एव भवति। यथा सर्वेषु रूपेषु भवन्तः पश्यन्ति यत् गम् इति धातुः अस्ति। सर्वत्र स्य इति विकरणम् अस्ति। विकरणात् पूर्वम् इकारः अपि अस्ति। सकारस्य स्थाने सर्वत्र ष वर्णः अपि जातः अस्ति। मात्रं प्रत्ययाः एव भिन्नाः सन्ति। इदानीम् उत्तमपुरुषस्य क्रियापदानि पश्यामः। गम् धातोः उत्तमपुरुषे गमिष्यामि, गमिष्यावः, गमिष्यामः इति क्रियापदानि भवन्ति। वयं पश्यामः यत् एतेषु क्रियापदेषु सर्वत्र गम् धातुः अस्ति। क्रमशः मि, वः, मः इति प्रत्ययाः सन्ति। मध्ये स्य इति विकरणम् अस्ति। स्य विकरणात् पूर्वम् इकारः अस्ति। सर्वत्र स्थाने ष वर्णः अपि जातः अस्ति। एतावत् कार्यं कृत्वा गमिष्यमि, गमिष्यवः, गमिष्यमः इति अशुद्धानि एव क्रियापदानि प्राप्नुमः। एतानि पदानि कथं शुद्धानि भवेयुः? तदर्थम् उत्तमपुरुषस्य कृते इतोपि एकः नियमः अस्माभिः ज्ञातव्यः भवति। कः एषः उत्तमपुरुषस्य कृते नियमः? उत्तमपुरुषे स्य इति विकरणस्य अकारस्य स्थाने दीर्घः आकारः करणीयः। स्य इति विकरणे कुत्र अकारः अस्ति? सम्यक् य वर्णात् परे अवर्णः अस्ति। एतस्य एव अकारस्य स्थाने दीर्घः आकारः करणीयः। तर्हि क्रमशः गमिष्यामि, गमिष्यावः, गमिष्यामः इति शुद्धानि क्रियापदानि भवन्ति। ज्ञातं खलु दृट्लकारस्य क्रियापदानां निर्माणं कियत् सरलम् अस्ति इति। गतभागे द्वितीयं वाक्यं किमासीत्? अद्य सोमवासरः, श्वः मङ्गलवासरः भविष्यति इति वाक्यम् आसीत्। अस्मिन् वाक्ये भविष्यति इति दृट्लकारस्य क्रियापदम् अस्ति। अत्र अपि वर्तमानकालवत् एव धातुः प्रत्ययः च भवति।
अस्तु, धातुं प्रत्ययं च मेलयित्वा दृट्लकारस्य क्रियापदं निर्मामः। भविष्यति इत्यत्र भू इति धातुः भवति। तस्मात् भूधातोः प्रथमपुरुषे एकवचने ति इति प्रत्ययं कुर्मः। भू ति इति भवति। अस्माभिः पूर्वम् एकः नियमः पठितः यत् दृट्लकारे स्य इति विकरणं मध्ये आगत्य तिष्ठति। अतः अत्रापि मध्ये स्य इति योजयामः। भू स्य ति इति भवति। भू इति धातुः अपि सेट् भवति, अर्थात् भूधातुः अपि इकारयुक्तः भवति। सः इकारः कुत्र आगच्छति? इकारः स्य इति विकरणात् पूर्वम् आगत्य तिष्ठति। भू इ स्य ति इति भवति। दृट्लकारे एतावत् कार्यं तु सेट् धातूनां कृते कर्तव्यम् एव भवति। भूधातोः विषये इतोपि केचन नियमाः स्मर्तव्याः भवन्ति। तत्र प्रथमः, भू इति धातोः यः ऊकारः भवति तस्य स्थाने वयम् ओकारं कुर्मः। भ ओ इति मेलनेन भो इति भवति। अनन्तरं तस्य ओकारस्य स्थाने औ इति कुर्मः। भ औ इति मेलनेन भौ इति भवति। अन्ये नियमाः तु पूर्ववत् एव भवन्ति। अधुना भौ इ स्य ति इति भवति। अत्रापि सकारः इकारात् परे अस्ति खलु, अतः स्थाने ष इति भवति। मेलनेन भविष्यति इति दृट्लकारस्य क्रियापदं भवति। अधुना भूधातोः अन्यानि अपि रूपाणि पश्यन्तु। भविष्यतः भविष्यन्ति इति प्रथमपुरुषः। मध्यमपुरुषे भविष्यसि भविष्यथः भविष्यथा इति। उत्तमपुरुषे च भविष्यामि भविष्यावः भविष्यामः इति क्रियापदानि भवन्ति। एतेषु क्रियापदेषु मात्रं तः, अन्ति, सि, थः, थ, मि, वः, मः इति एतेषां प्रत्ययानामेव क्रमशः परिवर्तनं कर्तव्यं भवति। अन्यत् सर्वं कार्यं तु भविष्यति इति रूपवत् एव भवति। यथा सर्वेषु रूपेषु भवन्तः पश्यन्ति यत् भू इत्यस्य ऊ स्थाने ओ, अनन्तरं औ इति जातम् अस्ति। सर्वत्र स्य इति विकरणम् अस्ति। विकरणात् पूर्वम् इकारः अपि अस्ति। सकारस्य स्थाने सर्वत्र ष वर्णः अपि जातः अस्ति। मात्रं प्रत्ययाः एव भिन्नाः सन्ति। परन्तु उत्तमपुरुषे स्य इति विकरणस्य यः अकारः अस्ति तस्य स्थाने दीर्घम् आकारं कर्तुं न विस्मरन्तु। अद्य मम उपवासः, श्वः भोजनं करिष्यामि इति गतभागस्य तृतीयं वाक्यम् अस्ति। अस्मिन् वाक्ये करिष्यामि इति दृट्लकारस्य क्रियापदम् अस्ति। अत्रापि वर्तमानकालवत् एव धातुः प्रत्ययः च भवति। धातुं प्रत्ययं च मेलयित्वा दृट्लकारस्य क्रियापदं निर्मामः। करिष्यामि इत्यत्र कृ इति धातुः भवति। तस्मात् कृ धातोः उत्तमपुरुषे एकवचने मि इति प्रत्ययं कुर्मः। कृ मि इति भवति। मध्ये स्य इति विकरणं योजयामः। कृ
स्या मि इति भवति। कृ इति धातुः अपि सेट् भवति, अर्थात् कृ धातुः अपि इकारयुक्तः भवति। सः इकारः कुत्र आगच्छति? सम्यक्, इकारः स्य इति विकरणात् पूर्वम् आगत्य तिष्ठति। कृ इ स्य मि इति भवति। कृ धातोः विषये इतोपि केचन नियमाः भवन्ति। तत्र प्रथमः, कृ इति धातोः यः ऋकारः भवति तस्य स्थाने वयम् अर् इति कुर्मः। क अर् इति मेलनेन कर् इति भवति। अन्ये नियमाः तु पूर्ववत् एव भवन्ति। अधुना कर् इ स्य मि इति भवति। अत्रापि सकारः इकारात् परे अस्ति खलु, अतः स्थाने ष इति भवति। मेलनेन करिष्यमि इति भवति। उत्तमपुरुषस्य एकवचनं खलु, अतः स्य इत्यस्य यः अन्तिमः अवर्णः अस्ति तस्य स्थाने दीर्घः आकारः भवति। करिष्यामि इति दृट्लकारस्य क्रियापदं भवति। अधुना कृ धातोः अन्यानि अपि रूपाणि पश्यन्तु। करिष्यति, करिष्यतः, करिष्यन्ति इति प्रथमपुरुषः। मध्यमपुरुषे करिष्यसि, करिष्यथः, करिष्यथ इति। उत्तमपुरुषे करिष्यामि इति क्रियापदं तु अस्माभिः निर्मितम् एव। द्विवचने बहुवचने च क्रमशः करिष्यावः, करिष्यामः इति क्रियापदानि भवन्ति। एतेषु क्रियापदेषु मात्रं ति, टः, अन्ति, सि, थः, थ, मि, वः, मः इति एतेषां प्रत्ययानामेव क्रमशः परिवर्तनं कर्तव्यं भवति। यत्र उत्तमपुरुषः न भवति तत्र स्य इत्यस्य अकारस्य दीर्घः अपि न भवति। यथा करिष्यति, करिष्यसि इत्यादौ। अन्यत् सर्वं कार्यं तु करिष्यामि इति रूपवत् एव भवति। यथा सर्वेषु रूपेषु भवन्तः पश्यन्ति यत् कृ इत्यस्य ऋस्थाने अर् इति जातम् अस्ति। मेलनेन कर् इति कृतम् अस्ति। सर्वत्र स्य इति विकरणम् अस्ति। विकरणात् पूर्वम् इकारः अपि अस्ति। सकारस्य स्थाने सर्वत्र ष वर्णः अपि जातः अस्ति। मात्रं प्रत्ययाः एव भिन्नाः सन्ति। का भागे अन्तिमं वाक्यं किमासीत्? एवं, श्वः मम विद्यालये उत्सवः, अहं पारितोषिकं लप्स्ये इति वाक्यम् आसीत्। अस्मिन् वाक्ये क्रियापदं किमस्ति? उत्तमम्, अत्र लप्स्ये इति क्रियापदं भवति। लप्स्ये इति क्रियापदं दृट्लकारे भवति। लप्स्ये इत्यत्र कः पुरुषः किञ्चवचनम् अस्ति इति ज्ञातुम् आदौ लभ् धातोः दृट्लकारस्य सर्वाणि रूपाणि एकवारं पश्यामः। तत्र प्रथमपुरुषे लप्स्यते, लप्स्येते, लप्स्यन्ते इति। मध्यमपुरुषे लप्स्यसे, लप्स्येथे, लप्स्यध्वे इति। उत्तमपुरुषे च लप्स्ये, लप्स्यावहे, लप्स्यामहे इति क्रियापदानि भवन्ति। एवं प्रकारेण वयं पश्यामः यत् लप्स्ये इति क्रियापदं लभ् धातोः उत्तमपुरुषस्य एकवचने भवति। अधुना लप्स्ये इति एतस्य क्रियापदस्य निर्माणं वयं कुर्मः।
लभ इति धातुः आत्मनेपदे भवति। आत्मनेपदे के प्रत्ययाः भवन्ति इति स्मरन्ति खलु? उत्तमम्। ते, इते, अन्ते, से, इथे, द्वे, इ, वहे, महे इति प्रत्ययाः आत्मनेपदे भवन्ति। एवं तर्हि उत्तमपुरुषे एकवचने कः प्रत्ययः भवति? इ इति प्रत्ययः भवति। अतः लभ धातुना सह इ इति प्रत्ययं योजयामः। लभ इ इति भवति। दृट्लकारः खलु? अतः स्य इति विकरणं मध्ये योजयामः। लभ स्य इ इति भवति। लभ इति धातुः अनिट् भवति। अनिट् धातूनां विषये एकः नियमः सर्वदा स्मरणीयः। अनिट् धातुषु स्य इति विकरणात् पूर्वम् इकारः न योजनीयः। इकारः तु कुत्र योजनीयः? यत्र सेट् धातवः भवन्ति तत्र एव इकारः योजनीयः भवति। गम्, इ, स्य, ति। अत्र गम् धातुः सेट् भवति। अतः स्य इति विकरणात् पूर्वम् इकारं योजयामः। लभ इ, स्य, इ इत्यत्र तु स्य इति विकरणात् पूर्वम् इकारं न योजयामः। यतः लभ इति धातुः तु अनिट् भवति। अतः लभ स्य इ इत्येव भवति। लभ इ स्य इ इति तु अशुद्धं भवति। लभ स्य इ इत्यत्र पश्यन्तु, कुत्र गुणसन्धिः भवितुमर्हति? स्य इ इत्यत्र गुणसन्धिः भवति। अकारस्य इकारस्य च स्थाने ये वर्णः भवति। लभ स्ये इति भवति। लभ धातोः विषये दृट्लकारे एकः नियमः इतोपि स्मरणीयः। दृट्लकारे लभ इत्यस्य भ स्थाने प भवति। लप् स्ये इति भवति। मेलनेन लप्स्ये इति उत्तमपुरुषस्य एकवचनस्य क्रियापदं भवति। लभ धातोः अन्यानि क्रियापदानि अपि पश्यामः। प्रथमपुरुषे एकवचने लभ धातोः ते प्रत्ययः भवति। भ स्थाने प वर्णः करणीयः। स्य इति विकरणं च मध्ये योजनीयः। लप्स्यते इति क्रियापदं निर्मितं भवति। लप्स्य इति एतावतः भागस्य निर्माणं तु सर्वेषु क्रियापदेषु भवति एव। अधुना प्रत्ययान् योजयित्वा सर्वेषां क्रियापदानां निर्माणम् अस्माभिः कर्तुं शक्यते। आत्मनेपदे प्रथमपुरुषस्य द्विवचने कः प्रत्ययः भवति? इते इति प्रत्ययः भवति। लप्स्य इते इत्यत्र गुणसन्धिः भवति। लप्स्येते इति द्विवचनस्य क्रियापदं भवति। अन्ते इति प्रत्ययस्य योजनेन लप्स्यन्ते इति भवति। मध्यमपुरुषे से इति योजनेन लप्स्यसे इति, इथे इति योजनेन लप्स्यथे इति, द्वे इति योजनेन लप्स्यध्वे इति भवति। उत्तमपुरुषस्य एकवचने लप्स्ये इति तु वयं पूर्वमेव निर्मितवन्तः। द्विवचने वहे इति प्रत्ययस्य योजनेन लप्स्यावहे इति भवति। अत्र स्य इत्यस्य अकारस्य
दीर्घम् आकारं कुर्मः। महे इति प्रत्ययः बहुवचने भवति। अत्रापि लप्स्या इत्यस्य अन्तिमस्य अकारस्य स्थाने दीर्घः आकारः भवति। लप्स्यामहे इति क्रियापदं भवति। अस्मिन् भागे ऋट्लकारस्य क्रियापदानां निर्माणं वयं सामान्यतया ज्ञातवन्तः। एतावता अष्टमस्य अभ्यासस्य प्रथमः भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।